तद्देव कारयसि निजाज्ञैव भक्तेष्वनन्यशरणेषु कृपावती च। माता करोति तनयस्य कृते शुभानि कर्माणि तस्य पठने वृषमे दुःखं वृद्धौ सुखं च यदा त्रिलोके धर्मक्षयश्चापि तदा भवत्या धर्मं समुद्धर्तुमधर्मवृद्धं मातुं देवेश निर्जदेहि स ईढ्यते सर्वद एव सर्वैः पत्न्या च पूजैश्च समं गिरीश किनामुदे वृषसन्निधाने संवर्षणाख्यं फलदे विरारि त्वमेव भद्रेश्वरसो हयास्यं भद्रासो वर्षे मुनियस्तु वन्दी प्रह्लाद उच्चैर्हरिवर्षवासी विश्वातिशाखेन्द्रहरिं च नौति श्रीपेरुमाले खलु कामरूपं तं रम्यते मत्स्यतनुं मनुश्च हिरण्मये कुरुगूर्मशरीरपादं स्तुवन्ति नारायणवर्यमाचा अन्योन्यसाहाय्यकराश्च सर्वे मायुद्धवार्ता भुवनत्रयेस्तु त्वदिच्छया सूर्यशशाङ्कवह्निवायुवादयो देवि सूर्यास्वगानि कर्माणि कुर्वन्ति तते स्वतन्त्रास्तस्यै नमस्तेस्तु महानुग्रहान्ते सेनैव वीर्येण देवोऽयमेवं तरुमोहि धर्ममहावरुश्च ततो विधिस्तु दरिवन्ति चेष्टतो येयो विहीनं अभिवीक्ष्य भीतं निमीलगाक्षः सकलं विचिन्त्य जानन् सुतां दक्षं भानुवाच पुत्राहरिं पश्यदूर्जटिं च यौनष्टशक्तिकोपात् ततो जगत्मारयोऽसि यूयं शक्तिं तपोधि गुरुतप्रसन्ना शक्ते प्रसादेन पूर्ववत्तौ स्यादां यशो कृत्किरणेन वक्ता शक्तिश्च यत्त्वापरत्यमोघं मे एतत्कुलं व्याधिनार्थदां च शौर्यद्वारेण यादो विराक्तदोषं त्वं स्वेच्छया दौर्बहुले यशोदानन्दात्मजा स्वाविदजीवजाले अजायदा भक्तजन्यातिहन्त्री सर्वं नियन्त्री सकलार्थदात्री सर्वत्र देवी नाम संकीर्तनं श्रीमहादेवी नमः। अम्बे नारायणा देवी आगम्य देवर्षिमुखं प्रसन्नाः द्विजोऽभूवुः किल शीर्षचित्ताः तैर्मायया सन्नमृतिकृता गौः साप्रेषिता गौतमहोमशालाम् अगान्मुनेत्युक्वदयेव वन्कौ हुङ्कारमात्रेण पपाकचोभ्याम् हदा गौरिह गौतमेने युच्छेन्द्रजाप्रोच्य मुनिं निहिन्दो सचेतनोपप्रलयाननावस्थान्नेत्रप्रशपन्नुवाचा हृदेषु यज्ञेषु निवृत्तिशास्त्रेषु विद्युजामो विमुखत्वमस्तु निषिद्धकर्माचरणे रतास्तस्त्रिया प्रजामोऽपि तथा भवन्तु सत्सङ्गमो मास्तु जगज्जनन्या कदामृदेवो नरति खलु स्यात् पाषाण्डकालिकवृत्तिपावैः पीडाभवेद्वो नरकेषु नित्यम् उक्तैव मायो मुनिरेत्य गायत्राख्यां कृपाद्रं भवतीं नमामः त्वमात्मदुःखं कुजगाय दत्तं दातुः सदा नर्थतमेव विद्धि सदेदशीतवास्यमिदं नरिञ्जित् वस्तु त्वदन्यत्र कुतैव भासि देवासुरासत्पनरादिरूपा विश्वात्मिके सततं नमोऽस्तु
यथेच्छसि तथा कुरु कामेश्वरि जगन्माता सच्चिदानन्दविग्रहे गृहाणामाचिवां प्रीत्या प्रसीद परमेश्वरी അക്ഷരത്തേരിൽ വലം വച്ചു വരുന്നു വിശ്വവിധായിക മൂകാംബിക. അക്ഷരത്തേരിൽ വലം വച്ചു വരുന്നു വിശ്വവിധായിക മൂകാംബിക. നക്ഷത്രമുത്തുകൾ മിന്നുന്നൊരാ